मूकपञ्चशती पादारविन्दशतकं श्लोकास् 21 to 30। नमस्या संसज्जन् नमुचि परिपन्ति प्रणयिनी निसर्गप्रेङ्कोलर् कुरलकुलकालाय शबले न कच्चाया दुग्धो दधि पयसिते वैद्रुमरुचां प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्ति प्रियतमे क्षणाते कामाक्षी त्रिभुवनपरीतापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसं ययो सान्ध्यं रोचिः सततमरुणिम्ने स्पृहयते ययो चान्द्री कान्तिः परितपति दृष्ट्वा नखरुचिं ययोपाकोद्रेकं पिपटिषति भक्त्या किसलयं मृधिं न कामाक्ष्य मनसि चरणौ तौ तनुमहे जगन्नेदं नेदं परमिति परित्यज्ययतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ गवेशं कामाक्षी ध्रुवमकृतकानां गिरिसुते गिरामैदम्पर्यं तव चरणमाहात्म्यगरिमा कृतस्नानं शास्त्रम् अमृतसरसी कामाक्षि नितरां ददानं वैषध्यं कलितरसमानन्दसुधया अलङ्कारं भूमेः मुनिजनमनश्चिन्मयमहा पयोदेहे हन्तस्तं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भव तिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्तां कामाक्षी प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतोवत् नकररुचिसम्पर्कि विबुधः स्रवन्ति स्रोतोवत् पटुमुखरितं हंसकरवैः दिनारम्भश्रीवत् नियतम् अरुणच्छायसुभगा मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगं सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमुकुटैः तटैर्निहाराद्रेः अधिकमनुना योगि मनसा विभिन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षी प्रकटयति ते पादयुगलं पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसभविभूतैः सचकितैः प्रवालैरम्भोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाढ्यं नियतजडमध्यैकशरणम् अदोषव्यासङ्ग सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगली।